ऋग्वेद प्रिया ऋग्वेद सेवाम् अवधारय। ीले पुरोहितं यज्ञस्य देवमृत्युजम् गोदानं रत्नदातामम् पूर्वे वीरवत्तमम् अध्येयं यज्ञभद्रं विश्वतः परिभूरसि स देवेषु गच्छति अग्निर्होता कलिक्रदसत्यचित्तस्सावस्तमः देवो देवेभिरागामत यदङ्गदाशुषे त्वमग्ने भद्रं कारिष्यसि तदेतत्सत्यभङ्गिरः उपत्वाग्ने दिवे देवे दोषावस्तर्धया वयं नमो वरन्तयेमासि देवीम् वर्धमानम् स्वेदमे सनभ्यदेव सोनवेज्ञे सोपायिनो भाव स्वस्त्रये ओम स्वस्ति। कृष्णजुर्वेद देवदेवोत्तमा देवता सार्वभौम अखिलाण्डकोटि ब्रह्माण्ड नायक भारती रमण मुख्य प्राणान्तर्यामि सीतापतिश्रीरामचन्द्र स्वामिन् भूपराक् यजुर्वेद प्रिया यजुर्वेद सेवाम् अवधारय। श्री गुरुभ्यो नमः। हरिः ओम्। सञ्च मे मयञ्च मे प्रियञ्च मे नकामश्च मे कामश्च मे सोमनसश्च मे वदनञ्च मे चेयश्च मे भस्यश्च मे यजश्च मे फलश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे शास्त्रञ्च मे सोच्च मे प्रसोच्च मे शैरञ्च मे लयश्च मे मृतञ्च मे यस्पञ्च मे मे धीवादुच्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे शोचा च मे सुधिरञ्च मे